ॐ गजाननं भूतगणादिसेवितं कपीतजम्बूफलचारुभक्षणम् उमासुतं शोकविनाशकारकं नमामि विघ्नेश्वरपादपङ्कजम्। मैं सहायक प्रोफेसर डॉक्टर धर्मेंद्र तिवारी, वेद विभाग जूथालाल संस्कृत महाविद्यालय मझौलिया पश्चिमी चंपारण। मैं आज वेद विषय के याज्ञवल्क्य शिक्षा के बारे में व्याख्यात्मक भाग के बारे में विचार विमर्श करने जा रहे हैं। तो अब हम लोग याज्ञवल्क्य शिक्षा के श्लोकों का व्याख्या करेंगे, उस पर विचार विमर्श करेंगे। ऐन्द्री तु मध्यमावृत्ति प्राजापत्या विलंबिता अग्नि मारुतयोर्वृत्ति सर्वशास्त्रेषु निंदिता। मध्यमावृत्ति तु ऐन्द्री विलंबिता वृत्ति प्रजापत्या भवति अग्नि मारुतयोः वृत्ति सर्वशास्त्रेषु गर्हिता। व्याकरणानुरोधेन यदि धातु पैरमैश्वर्ये भवति तस्मात् इंद्रः सर्वविद मैश्वर्यं प्रददाति इत्थं तत्संबंधिना वृत्तिरपि तथैवोपकरोति। अस्य विश्लेषणं यथा मध्यमा मध्ये स्थिता वृत्तिस्तु ऐन्द्री इंद्रो देवता अस्या इति इंद्रदेवता संबंधिता भवति इत्युपरिष्टादन्वयः। प्रजापति ब्रह्मा यथा विश्वप्रपंचं विरचयति तथैव तद्दैवत का वृत्तिरपि विलंबितायाः वृत्तेः प्रजापत्यत्वं बिभर्ति। अतो विलंबिता वृत्तिः प्राजापत्या भवति। अत्र तात्पर्यं विदं वर्तते यदीयमपि प्रजापतिस्तद् शिष्यहृदये वर्णधारणेन ग्रंथमुत्पादयति। पावकवायोर्योगात् दावाग्निना इत्यनेन सूच्यते यत् अग्निमारुतयोः मैत्री विद्यते येन प्रकारेण हानिर्जायते तथा द्योरग्निमारुतयोर्या द्रुता वृत्तिः सा वर्णानामग्रहेण हानिं विधते। एतद्देवाः अग्निमारुतयोः पावकवायुवः वृत्तिः या द्रुता नाम्नी सा सर्वशास्त्रेषु निखिलवाङ्मयेषु गर्हिता निंदिता भवति इति शेषः। अस्मिन् विषये नारदीय शिक्षायां विशेषोल्लेखः प्राप्यते। शास्त्रीकृतायां शांति व्याख्यायां मध्ये निधि प्रकारः उत्तानं सोन्नतं किंचित् सुव्यक्तांगुलिरंजितं सर्विच्चाकरं कुर्यात् प्रादेशोद्देशगामिनम्। स्वर्वितकरम उत्तानं च किंचित् सोन्नतं सुव्यक्तांगुलि रंजितं प्रादेशोद्देशगामिनं कुर्यात्। स्वराणां प्रदर्शने हस्तसन्निवेशं कथं कुर्यात् इत्याह आचार्यः। स्वर्वित स्वरं वेति इति स्वर्वित स्वरज्ञः। करम हस्तं स्वर प्रदर्शनार्थम उत्तानम ऊर्ध्वमुखम उपरि भागम कुर्यात् च पुनः किंचित् सामान्य रूपेण सोन्नतम उन्नतेन सहितम आंगुल्य अग्रभागेषु औन्नत्य सहितम सर्पफणाकारमित्यर्थः कुर्यात्। सुव्यक्तांगुलि सुव्यक्तः सुष्ठु प्रकारेण व्यक्तः सरलः अंगुल्यः ताभिः रंजितं प्रादेशोद्देशगामिनं प्रादेशस्य वितस्ति मात्रस्य उद्देशं स्थानं गन्तुंशीलः प्रादेशोद्देशगामी तथा विदं च पुनः कुर्यात्। विदधित
अंगुष्ठयोत्तरम पर्व तर्जन्युपरि यद् भवेत् प्रादेशस्य तु सोदेशः तन्मात्रं चालयेत् कर्म। अंगुष्ठस्य उत्तरम पर्व तर्जनी उपरि यत् भवेत् तु प्रादेशस्य उदेशः तन्मात्रं कर्म चालयेत्। व्याख्या प्रादेशोद्देश विषये ज्ञानाय एकस्य धनुषः कल्पना क्रियते यस्यां कल्पनायां यत् क च ट वर्णानां धनुषः आकृतिर्निर्मीयते यथा क च ट इयं स्थिति अंगुष्ठतर्जन्योर्मध्ये भवति। अंगुष्ठस्य तर्जनी पूर्व वर्तिनो मुख्याङ्गुले पर्व क इत्यारभ्य तर्जन्या द्वितीयाङ्गुलेः उपरि ट पर्यन्तं दीयमानं सूत्रम् और वीर्यस्थानीयं यत् दशाङ्गुलपरिमितं क ट रूपं मध्यन्तरालं यद् भवेत् सः क ट रूपात्मको अवकाशः तु निश्चयेन सोद्देशः इत्यत्र सोचि लोपे चेत् पादपूर्णमिति सूत्रेण स्वरलोपे गुणे कृते तद्रूपं प्रादेशस्य उदेशः प्रमाणस्थानं भवति। तन्मात्रं दशाङ्गुलान्तरं करं स्वरप्रदर्शनार्थं हस्तं चालयेत् चालनं कुर्यादिति। पर्व क से पुनश्च मनुष्य तीर्थोच्चम कृत्वा पितृतीर्थोदकं व्रजेत् नामितं करपृष्ठं तु स्वव्यक्ताङ्गुली मोक्षणम्। दक्षिणकरस्य मनुष्यतीर्थः ऊचं कृत्वा पितृतीर्थोदकं व्रजेत् करपृष्ठं तु नामितं कृत्वा सुव्यक्ताङ्गुली मोक्षणम्। दक्षिणकरस्य मनुष्यतीर्थम् इत्यस्मिन् विषये कोशकारेण अमरसिंहेनोक्तं यत् स्वल्पाङ्गुल्योर्मूले कायं मनुष्यमपि स्मृत्यन्तरादस्यैव संज्ञा एतद् पुष्ट्यर्थ लघुविष्णुवचनं यथा निवितहन्तकारेण मनुष्याणामस्तवर्जेत् तथा कोशस्य मध्यदेशेन नृतीर्थेन इदङ्गमुखः अत्र नृतीर्थेन मनुष्यतीर्थस्य ग्रहणं भवति। अपरञ्च निवितिकायतीर्थेन मनुष्यान् सनकादिकान् इति महर्षि याज्ञवल्क्य प्रतिपादित कायतीर्थस्य नृतीर्थस्य कथितत्वात् क्वचिच् करमध्यस्य प्रतिग्रहणग्रहणार्थम् अग्नितीर्थत्वेन कथयन्तीत्यपि बोध्यम्। ऊचं कृत्वा उपरि भागे विधाय पितृतीर्थेन एतन्नामकेन हस्तस्थानेन ऊदकं जलं यथा व्रजेत् गच्छेत् अत्रायमाशयः पितृतीर्थ प्रदेश दक्षिणप्लवं धारं कृत्वेति। करपृष्ठं हस्तस्य अधस्थलप्रदेशस्याङ्गुलीमूलभागं तु पुनः नामितं नम्रीभूतं विधाय अत्र निसृष्टार्थः पितृभ्यो जलदान समये या चुलकमुद्रा भवति तथा हस्तः करणीया वैशिष्ट्यञ्चात्र सुव्यक्ताङ्गुली मोक्षणं। सुव्यक्तानां सुस्पष्टानां पृथक् पृथक् व्यञ्जितानां मोक्षणं ऋजुभावत्वं यत्र तथा विधं करं हस्तं कुर्यात्। स्वरिते त्र्यंगुलम विद्यान्निपाते तु खडंगुलम उत्थाने तु नवांगुल्यम में तत् स्वारस्य लक्षणम्। स्वरिते त्र्यंगुलम विद्यात् निपाते तु खडंगुलम स्वरिता त्र्यंगुलम विद्यात् निपाते तु खडंगुलम उत्थाने तु नवांगुल्यम एतत् स्वारस्य लक्षणम्। अत्र पूर्व प्रतिपादितांग सन्निवेश विषये हस्तौ सुसंजता वीति अथ च उत्तानं सोन्नतम एतुक्त्वा हस्तस्य सर्वफलाकारं विधाय नासाग्रशं सूत्रविधानेन कृतकराङ्गुल्यग्रह विधन स्वर निर्देशकं परम पारदेश पर्यन्तगामिनं चालयेत् तत्रो
उच्चोदात स्थान विशेषात् स्वरित स्थान विशेषे करे परिवर्तिते सति त्रयंगुलम आंगुलीत्रयमंतरम विद्यात् जानीयात् अनेन प्रकारेण स्वरित स्थान विशेषात् मध्यभागात् वाम पार्श्वे उच्चोदात स्थानं गते करे शांगुलीत्रयम् अंतरम भव्यम निपाते तु मध्यभागात् अनुदात स्थानं प्रति प्राप्तस्याकस्तीत्यर्थ खडंगूली परिमितमनंतरम मिति भाव विद्यात् जानीयात्। उत्थाने अनुदातस्य स्थाने उदातं प्रतिगच्छतो हस्ते सेत्यर्थ तु पुनश्च नवांगुल्यम नवसंख्याकंगुलिमितमनंतरम जानीयात्। एतत् पूर्व प्रतिपादितं स्वारस्य स्वर संबंधी विषयस्य हस्त संचालनस्य लक्षणं लक्ष्ये नेति लक्षणं स्वरूपं सामान्य रूपेण कथितम् इति चेन्न। उदातं तु भ्रुवः प्रान्ते प्रचयं नासिकाग्रतः हृत प्रदेशे अनुदातं तु तिर्यगजात्यादिरीतितः। उदात तो भ्रुवः प्रान्ते प्रचयं नासिकाग्रतः अनुदातं तो हृत प्रदेशे जात्यादि तिर्जग ईरितः। उदातादीनां कानि स्थिति स्थानानि इति जिज्ञासा यामाह उदातम् इति। उदात्त मानेनोच्चारितमुच्च स्वरम उच्चैरुदातः तो निश्चित रूपेण भ्रुवः मने अक्षोरुपरिस्थिताया भ्रुकुटया प्रान्ते प्रदेशे निकटे दक्षिणे कर्णाग्र समीपे इति यावत् स्थितं हस्तेन प्रदर्शनं कुर्यात् प्रचयं विकृतं द्विविधमपि स्वरितं नासिकाया अग्रभागतः मूककर्णमूलपर्यन्तम् अनुदात निम्नगतिकं स्वरं नीचैरनुदातः तु निश्चयेन पुनः हृददेशे हृदय स्थल प्रदेशे हृदयाभिमुख्यस्थाने इति यावत् तथा चोक्तं हृदयनुदातः मूर्धन्युदातः श्रुतिमूले स्वरितः। येषामुदाहरणानि क्रमेण यथा अग्नायितुदातस्य त्वा इत्यनुदातस्य प्रजावतीरिति प्रजा त्विंग इत्यवग्रहात् परौ स्वरित प्रचयौ तथा च एवं जात्यादयो भीता इति यथा त्र्यंबकं यजामहे सुगंधिं पुष्टिवर्धनम उर्वारुकमेव वन्दनानृतुर्मुक्षीयमामृतात् इत्यादय अनेन प्रकारेण सामान्य रूपेण तत्र तत्र स्थितानां मुखोद्गीति गिरितानामुदादि त्रयाणां करेण प्रदर्शनं विधाय सम्प्रति अष्टौ स्वरान् इत्येतेषां कथयितुं योग्यानां स्वरितोपयुक्तानां जात्यादीनां हस्तेन प्रदर्शने यत् किंचित् वैशिष्ट्यं आह तिर्यगिति जात्यादि जात्या अभिनिहित क्षय प्रशीलिष्टेति चत्वारः अनुदातात् परास्वरितः। अत्र कथं स्वरणीया इति जिज्ञासायां तिर्यक्यद्युदातः परो न भवति तदा एते पितृपिण्डप्रदानमुद्रावत् दक्षिणतः अर्धान्युब्जं हस्तं कृत्वा उदातस्येत परो भवेत् तर्हि मनुष्यदानमुद्रावत् वामतः पूर्णेन्दुब्जः हस्तं कृत्वा च स्वर्णीया इति ईरितः प्रतिपादितः वेद विधिराचार्यैः इति। तथा चोक्तं चत्वार स्थिर्जगः स्वरितः अनुदातं चेत पूर्वतिर्जं निहत्य काण्डस्य ऋजुं निहत्य प्रणिहन्यते उदाते। उदाहरणक्रमेण वैष्णव्यो इति जात्यः वेदोषी इति अभिनेता अभ्यर्षत इति क्षैप्रः अभिन्धतामुखे प्रचलिष्टः एते चत्वारः उदात परत्वाभावात् अर्धन्युब्जः भवन्ति उदाते परभूते यथा भूर्भुवः स्वरोदेरिव इति जात्यः परस्वे विनोर्बाहुभ्यां
इति अभिनीतः विश्वसन्यतृणम् इति क्षैप्रः श्रोचीयेति इति प्रश्लिष्टः अत्रायमभिप्रायः उपर्युक्तः अनुदातपूर्वा संत जात्यादयः पुण्यं नुजाः भवन्ति। खडंगुलं तु जात्यस्य हस्तस्य अनुदतस्य च तच्चतुर्भागमात्रं तु हस्ते तेनैव वर्तयेत्। जात्यस्य हस्तस्य तु खडंगुलम् अनुपथस्य च चतुर्भागमात्रं हस्तं तेनैव वर्तयेत्। जात्यस्य पूर्ण अर्धन्युब्ज अन्यतरस्वर प्रदर्शकस्य हस्तस्य मध्यस्थानात् अनुदातस्थानं प्रतिगच्छतः बाहो तु निश्चयेन पुनः खडंगुलं खडसंख्याक मंगुलम अनंतरम स्यादित्यर्थः। अनुपथस्य मूलस्थान विशेषात् हृत पार्श्व स्थितं हस्तसंचालनं कृत्वा पुनरावर्तित हस्तमार्गस्य च पुनः खडंगुल परिमितमेवान्तरं जायते। अनेन प्रकारेण तिर्यकस्वरिणीयान्तरं कथयित्वा साम्प्रतम् अर्धन्युब्जस्थले शुक्लयजुर्वेदीय प्रातिशाख्यं प्राप्तम् अनुदातं चेत पूर्वं तिर्जं निहत्य इति विधानेन पितृतीर्थनिम्नीकरणं तत्रान्तराले मान स्थान विशेषमाह तच्चतुरिति तु किन्तु अर्धन्युब्जे इति यावत् तस्य खडंगु विशेषमाह तच्चतुरिति तु किन्तु अर्धन्युब्जे इति यावत् तस्य खडंगूलान्तरस्य चतुर्भागमात्रं चतुरांश परिमितं खडंगूलस्य चतुर्थांश सार्धांगूल प्रमाणं तं पितृतीर्थेन निम्नगामिनं कृत्वा हस्तं हृदय पार्श्वं स्थितम् इति। तथा च करम तेन एव खडूलान्त स्थितेन मार्गेण इव वर्तयेत्। हृदय प्रदेश स्थानात् मध्ये प्रापयेत् मूलस्थानं मानयेत्। अत्रायं विमर्शः अर्धन्युब्जाम्रे स्थाने मूलस्थाने स्थानवर्तिनं करं पितृतीर्थस्थानात् सार्थैकाङ्गुलानन्तरं नम्रीभूतेन सम्पन्नधर्मञ्जुब्जं तस्मादित प्रदेशं यावत् खडसंख्यकाङ्गुलानन्तरं मण्डलाकृतिं चालयित्वा भूयोऽपि मूलस्थानपर्यन्त मानयेत्। एतद्देवार्धन्युब्जता जात्यादीनामनुदातपूर्वाणां यदि चेदेतेभ्यः परत उदातः संभवे तदा तु तिरश्चीन निहननं पितृतीर्थनिम्नीकरणात्मक पोद्यम शुक्लयजुर्वेदीय प्रातिशाख्योक्त इरीजुं निहत्य परिहन्यत उदाते इति निर्देशात् उत्तानमेव करं प्राक मूलस्थानात् हृदय समीपं भूयः खडंगुलानन्तरात्मके मध्ये प्रत्यावर्तनं विधाय च परिहन्यते। पूर्वं ऋग जुत्वाख्यानात् सम्प्रति न्युब्जता सूचिता परिहन्यत इत्यत्र प्रोपसर्जना च पूर्णता द्योतते। अस्मात् कारणादेव मनुष्यतीर्थेन नीची क्रियते। एतद्देवात्र पुण्यमुब्जा भवति। इत्थम् उदातादीनां हस्तप्रदर्शनं गदितम्। स्वरोद्भव स्थानानि तु प्रातिशाख्य प्रोक्तानि सवनक्रमेणोरः कंठभ्रूमध्यानि इति त्रीणि भवन्ति। यथा चोक्तं प्रातिशाख्ये आयाम मार्दवाभिघातः। अत्र आयामो नाम ऊर्ध्वगमनं शरीरस्य, मार्दवं नाम गात्राणाम् अभिघातः, तिर्यग्गमन गात्राणाम्। अस्मिन् विषये सिद्धान्तकौमुदीकाराः विशेषेण निर्दिशन्ति। उत्पद्यमानः केश्वरः उदातादिभेदेन कथं परिगण्यन्ते इति तत्रैवोह्यं
विस्ताराद नापेक्षितम मात्रा। तो मैं अपनी वाणी को आज यहीं विराम देता हूँ। फिर कल हम लोग याज्ञवल्क्य की शिक्षा के व्याख्या भाग के अगले विषय पर हम लोग विचार विमर्श करेंगे। तब तक के लिए मैं अपनी वाणी को विराम देता हूँ। जय हिंद, जय भारत, धन्यवाद।